ॐ श्रीगणेशाय नमः। दुर्वासा उवाच मातस्ते महिमां वक्तुं शिवेनापि न शक्यते। भक्त्याहं स्तोतुमिच्छामि प्रसीद मम सर्वदा। श्रीमातस्त्रिपुरे परात्परतरे देवि त्रिलोकी महा। सौन्दर्यार्णवमन्थनोद्भवसुधा प्राचुर्यवर्णोज्ज्वलम्। उद्यद्भानुसहस्रनूतनजपा पुष्पप्रभन्ते वपुः। स्वान्ते मे स्फुरतु त्रिकोणनिलयम् ज्योतिर्मयं वाङ्मयम्। आदिक्षान्तसमस्तवर्णसुमणिप्रोते वितानप्रभे। ब्रह्मादिप्रतिमा विकीलितषडाधाराब्जकक्षोन्नते। ब्रह्माण्डाब्जमहासने जननिते मूर्तिं भजे चिन्मयीम्। सौषुम्नायतपीतपङ्कजमहामध्यत्रिकोणस्थिताम्। या बालेन्दुदिवाकराक्षि मधुरा या रक्तपदमासना। रत्नाकल्पविराजिताङ्गलतिका पूर्णेन्दुवक्त्रोज्ज्वला। अक्षस्रक्सृणिपाशपुस्तककरा या बालभानुप्रभा। तां देवीं त्रिपुरां शिवां हृदि भजे भीष्टार्थसिद्ध्यै सदा। वन्दे वाग्भवरमैदवात्मसदृशं वेदादिविद्यागिरो। भाषादेशसमुद्भवाः पशुगताश्छन्दांसि सप्तस्वरान्। तालान् पञ्चमहाध्वनीन् प्रकटयत्यात्मप्रकाशेन यत् तद्बीजं पदवाक्यमानजनकम् श्रीमातृके ते परम्। त्रैलोक्यस्फुटमन्त्रतन्त्रमहिमा स्वात्मोक्तिरूपं विना। यद्बीजं व्यवहारजालमखिलम् नास्त्येव मातस्तव। तज्जाप्यस्मरणप्रसक्तसुमतिः सर्वज्ञतां प्राप्य कः। शब्दब्रह्मनिवासभूतवदनो नेन्द्रादिभिस्पर्धते। मात्रायात्र विराजतेति विशदा तामष्टधा मातृकाम्। शक्तिं कुण्डलिनीं चतुर्विधतनुं यस्तत्त्वविन्मन्यते। सो विद्याखिलजन्मकर्मदुरितारण्यं प्रबोधाग्निना। भस्मीकृत्य विकल्पजालरहितो मातुः पदं तद्व्रजेत्। तत्ते मध्यमबीजमम्बकलयाम्यादित्यवर्णं क्रिया। ज्ञानेच्छाद्यमनन्तशक्तिविभवव्यक्तिं व्यनक्तिस्फुटम्। उत्पत्तिस्थितिकल्पकल्पिततनुस्वात्मप्रभावेन यत् काम्यं ब्रह्महरीश्वरादिविबुधैः कामं क्रियायोजितैः। कामान् कारणतान् गतान् गणितान् कार्यैरनन्तैर्मही। मुख्यैः सर्वमनोगतैरधिगतान् मानैरनैकैः स्फुटम्। कामक्रोधसलोभमोहमदमात्सर्यारिषट्कञ्च यत् बीजं भ्राजयति प्रणौमि तदहन्ते साधु कामेश्वरी। यद्भक्ताखिलकामपूर्णचणस्वात्मप्रभावं महा। जाड्यध्वान्तविदारणैकतरणिज्योतिः प्रबोधप्रदम्।
यद्वेदेषु च गीयते श्रुतिमुखं मात्रात्रयेणोमिति श्रीविद्ये तव सर्वराजवशकृत्तत्कामराजं भजे। यत्ते देवि तृतीयबीजमनलज्ज्वालावली सन्निभम् सर्वाधारतुरीयशक्तिपरमब्रह्माभिधाशब्दितम् मूर्धन्यान्तविसर्गभूषितमहङ्कारात्मकं तत्परम् भ्राजद्रूपमनन्यतुल्यममितस्वान्ते ममद्योतताम् सर्वं सर्वत एव सर्गसमये कार्येन्द्रियाण्यन्तरा तत्तद्दिव्यऋषिककर्मभिरियं संव्यश्नुवानापरा वागर्थव्यवहारकारणतनुःशक्तिर्जगद्रूपिणी यद्बीजात्मकताङ्गता तव शिवे तन्नौमि बीजं परम्। अग्नीन्दुद्युमणिप्रभञ्जनधरा नीरान्तरस्थायिनी शक्तिर्ब्रह्महरीशवासवमुखा मर्त्यासुरात्मस्थिता सृष्टस्थावरजङ्गमस्थितमहा चैतन्यरूपा च या यद्बीजस्मरणेन सैव भवति प्रादुर्भवत्यम्बिके। स्वात्मश्रीविजिताज विष्णुमघवश्रीपूरणैकव्रतम् सद्विद्या कविता विलासलहरी कल्लोलिनी दीपकम् बीजयन्त्रिगुणप्रवृत्तिजनकम् ब्रह्मेति यद्योगिनः शान्ताः सत्यमुपासते तदिहते चित्ते दधे श्रीपरे। एकैकं तव मातृके परतरं संयोगि वा योगि वा विद्यादिप्रकटप्रभावजनकं जाड्यान्धकारापहम् यन्निष्ठाश्च महोत्पलासनमः विष्णुप्रहरत्रादयो देवास्वेषु विदिष्वनन्तमहिमस्फूर्तिं ददत्येव तत्। इत्थं त्रीण्यपि मूलवाग्भवमहाश्रीकामराजस्फुरत् शक्याख्यानि चतुश्रुतिप्रकटितान्युत्कृष्टकूटानि ते भूतर्तुश्रुतिसङ्ख्यवर्णविदितान्यारक्तकान्ते शिवे यो जानाति स एव सर्वजगतां सृष्टिस्थितिध्वंसकः ब्रह्मा योनिरमासुरेश्वरसुरहृल्लेखाभिरुक्तैस्तथा मार्तण्डेन्दुमनोजहंसवसुधा मायाभिरुक्तंसितैः सोमाम्बुक्षितिशक्तिभिः प्रकटितैर्बाणाङ्गवेदैः क्रमात् वर्णैः श्रीशिवदेशिकेन विदितां विद्यान्तवाम्बाश्रिये। नित्यं यस्तव मातृकाक्षरसखीं सौभाग्यविद्यां जपेत् सम्पूज्याखिलचक्रराजनिलयां सायन्तनाग्निप्रभाम् कामाख्यं शिवनाम तत्त्वमुभयं व्याप्यात्मना सर्वतो दिव्यन्तीमिह तस्य सिद्धिरचिरात् स्यात् तत्स्वरूपैकता। काव्यैर्वा पठितैः किमल्पविदुषां जोगुष्यमाणैः पुनः किन्तैर्व्याकरणैर्विभो बुधिपया किं वाभिधानश्रिया एतैरम्बनभो भवीति सुकविस्तावत्तव श्रीमतोर्यावन्नानुसरीसरीति सरणिं पादाब्जयोः पावनीम् गेहन्नाकतिगर्वितः प्रणमति स्त्रीसङ्गमो मोक्षति
द्वेषो मित्रतिपातकं सुकृततीक्ष्मावल्लभो दासति मृत्युरवैद्यति दूषणं सुगुणति त्वत्पादसंसेवनात् त्वां वन्दे भवभीतिभञ्जनकरीं गौरीं गिरीशप्रियाम् आद्यैरग्निरविन्दुबिम्बनिलयैरम्बत्रिलिङ्गात्मभिर्मिश्रारक्तसितप्रभैरनुपमैर्युष्मत्पदैस्तैस्त्रिभिः स्वात्मोत्पादितकाललोकनिगमावस्तामरादित्रयैरुद्भूतं त्रिपुरेति नाम कलयेत् यस्ते सदन्यो बुधः आद्यो जाप्यतमार्थवाचकतया रूढस्वरः पञ्चमः सर्वोत्कृष्टतमार्थवाचकतया वर्णः पवर्गान्तकः वक्तृत्वेन महाविभूतिसरणिस्त्वाधारगो हृद्गतो भ्रूमध्ये स्थित इत्यतः प्रणवता ते गीयतेऽम्बागमैः गायत्री सशिरास्तुरीयसहिता सन्ध्यामयीत्यागमैराख्याता त्रिपुरे त्वमेव महतां शरमप्रदा कर्मणाम् तत्तद्दर्शनमुख्यशक्तिरपि च त्वं ब्रह्मकरमेश्वरी करतारहन् पुरुषो हरिश्च सविता बुद्धः शिवस्त्वं गुरुः अन्नप्राणमनः प्रबोध परमानन्दैश्चिरः पक्षयुक् उच्चात्मप्रकटैर्महोपनिषदां वाग्भिः प्रसिद्धीकृतैः कोशः पञ्चभिरेभिरम्ब भवति मे तत्प्रलीनामिति ज्योतिः प्रज्वलदुज्ज्वलात्मचपलाम् यो वेद स ब्रह्मवित् सच्चित्तत्वमसीति वाक्यविदितैरध्यात्मविद्या शिव ब्रह्माख्यैरखिलप्रभावमहितैस्तत्त्वैस्त्रिभिः सद्गुरोः त्वद्रूपस्य मुखारविन्दविवरात् सम्प्राप्य दीक्षामतो यस्त्वां विन्दति तत्त्वतस्तदहमित्यार्ये स मुक्तो भवेत् सिद्धान्तैर्बहुभिः प्रमाणगदितैरन्यैरविद्यातमो नक्षत्रैरिव सर्वमन्दतमसन्तावन्न निर्भिद्यते यावत्ते सवितेव सम्मतमिदं नोदेति विश्वान्तरे जन्तोर्जन्मविमोचनैकमिदुरन् श्रीशाम्भवं श्रीशिवे आत्मासौ सकलेन्द्रियाश्रयमनो बुद्ध्यादिभिः शोचितः करमाबद्धतनुर्जनिं च मरणं प्रैतीति यत्कारणम् तत्ते देवि महाविलासलहरी दिव्यायुधानाञ्जयस्तस्मात् सद्गुरुमप्युपेत्य कलये त्वामेव चेन्मुच्यते नानायोनिसहस्रसम्भववशाज्जाता जनन्यः कति प्रख्याता जनकाः कियन्त इति मे सेत्स्यन्ति चाग्रे कति एतेषां गणनैव नास्ति महतः संसारसिन्धोर्विधेर्भीतं मान्नितरामनन्यशरणं रक्षानुकम्पानिधे देहक्षोभकरैर्व्रतैर्बहुविधैर्दानैश्च होमैर्जपैः सन्तानैर्हयमेधमुख्यसुमुखैर्नानाविधैः कर्मभिः यत्सङ्कल्पविकल्पजालमलिनं प्राप्यं पदन्तस्य ते दूरादेव निवर्तते परतरं मातः पदं निर्मलम्
पञ्चाशन्निजदेहजाक्षरमयैर्नानाविधैर्धातुभिर्बौहरतैः पदवाक्यमानजनकैरर्था विना भावितैः साभिप्रायवदर्थकर्मफलदैः ख्यातैरनन्तैरिदम् विश्वं व्याप्य चिदात्मनाहमहमित्युज्जृम्भसे मातृके श्रीचक्रं श्रुतिमूलकोश इति ते संसारचक्रात्मकम् विख्यातं तदधिष्ठिताक्षरशिवज्योतिर्मयं सर्वतः एतन्मन्त्रमयात्मिकाभिररुणं श्रीसुन्दरीभिर्वृतम् मध्ये पैन्दवसिंहपीठललिते त्वं ब्रह्मविद्या शिवे बिन्दुप्राणविसर्गजीवसहितं बिन्दुत्रिबीजात्मकम् षट्कूटानि विपर्ययेण निगदे तारत्रिबालाक्षरैः एभिः सम्पुटितं प्रजप्य विहरेत् प्रासादमन्त्रं परम् गुह्याद्गुह्यतमं सयोगजनितं सद्भोगमोक्षप्रदम् आताम्रार्कसहस्रदीप्तिपरमा सौन्दर्यसारैरलम् लोकातीतमहादयैरुपयुता सर्वोपमा गोचरैः नानाह्यर्घ्यविभूषणैरगणितैर्जाज्वल्यमानाभितः त्वं मातस्त्रिपुरारिसन्दुरीकुरुस्वान्ते निवासं मम शिञ्जन्नूपुरपादकङ्कणमहामुद्रासुलाक्षारसा लङ्काराङ्कितपादपङ्कजयुगम् श्रीपादुकालङ्कृतम् उद्भास्वन्नखचण्डखण्डरुचिरम् राजज्जपासन्निभम् ब्रह्मादित्रिदशासुरार्चितमहम् मूर्ध्नि स्मराम्यम्बिके आरक्तच्च विनातिमार्दवयुजा निःश्वासहार्येण यत् कौशेयेन विचित्ररत्नघटितैर्मुक्ताफलैरुज्ज्वलैः पूजत्काञ्चन किङ्किणीभिरभितः सन्नद्धकाञ्चीगुणैरादीप्तम् सुनितं बबिम्बमरुणं ते पूजयाम्यम्बिके कस्तूरीघनसारकुङ्कुमरजो गन्धोत्कटैश्चन्दनैरालिप्तं मणिमालयातिरुचिरम् ग्रैवेयहारादिभिः दीप्तं दिव्यविभूषणैर्जननिते ज्योतिर्विभास्वत्कुच व्याजस्वर्णघटद्वयं हरिहरब्रह्मादिपीतं भजे मुक्तारत्नसुवर्णकान्तिकलितैस्तैर्बाहुवल्लीरहम् केयूरोत्तमबाहुदण्डवलयैर्हस्ताङ्गुलीभूषणैः सम्पृक्ताः कलयामिहीरमणिमन् मुक्ताफलाकीलित ग्रीवापट्टविभूषणेन सुभगे कण्ठं च कम्बुश्रियम् तप्तस्वर्णकृतोरुकुण्डलयुगम् माणिक्यमुक्तोल्लसत् धीराबद्धमनन्यतुल्यमपरम् हैमञ्च चक्रद्वयम् शुक्राकारनिकारदक्षमपरम् मुक्ताफलम् सुन्दरम् बिभ्रत्कर्णयुगम् नमामि ललितम् नासाग्रभागम् शिवे उद्यत्पूर्णकलानिधिश्रीवदनम् भक्तप्रसन्नं सदा सम्फुल्लाम्बुजपत्रचित्रसुपमाधिक्कारदक्षेक्षणम् सानन्दं कृतमन्दहासमसत्कृत्प्रादुर्भवत्कौतुकम्
कुन्दाकारसुदन्तपङ्क्तिशशिभा पूर्णं स्मराम्यम्बिके शृङ्गारादिरसालयं त्रिभुवने माल्यैरतुल्यैर्वृतम् सर्वाङ्गीण सदङ्गरागसुरभिः श्रीमद्वपुरधूपितम् ताम्बूलारुणपल्लवाधरयुतम् रम्यं त्रिपुण्ड्रं ददत् भालन्दन्दनचन्दनेन जननि ध्यायामि ते मङ्गलम् जाती चम्पककुन्दकेसरमहा गन्धोद्गिरत्केतकी नीपाशोकशिरीषमुख्यकुसुमैः प्रोत्तंसिता धूपिता आनीलाञ्जनतुल्यमत्तमधुपश्रेणीव वेणी तव श्रीमातश्रयतां मदीयहृदयां भोजं सरोजालये रेखालभ्यविचित्ररत्नघटितम् हैमं किरीटोत्तमम् मुक्ता काञ्चन किङ्किणी गणमहाहीरप्रबद्धोज्ज्वलम् चञ्चच्चन्द्रकलाकलापमहितं देवद्रुपुष्पार्चितैर्माल्यैरम्बविलम्बितं सशिखरम् बिभ्रच्छिरस्ते भजे उत्क्षिप्तोच्च सुवर्णदण्डकलितम् पूर्णेन्दुबिम्बाकृतिच्छत्रं मौक्तिकचित्ररत्नखचितम् क्षोमांशुकोत्तंसितम् मुक्ताज्जालविलम्बितं सकलशम् नानाप्रसूनार्चितम् चन्द्रोट्टामरचामराणि दधते श्रीदेवि ते स्वश्रियः विद्यामन्त्ररहस्यविन्मुनिगण क्लुप्तोपचारार्चनाम् वेदादिस्तुतिगीयमानचरिताम् वेदान्ततत्त्वात्मिकाम् सर्वास्ताः खलु तुर्यतामुपगतास्त्वद्रश्मिदेव्यः परा त्वान्नित्यं समुपासते स्वविभवै श्रीचक्रनाथे शिवे एवं यः स्मरति प्रबुद्धसुमतिः श्रीमत्स्वरूपं परम् वृद्धोऽप्याशु युवा भवत्यनुपमस्त्रीणामनङ्गायते सोष्टैश्वर्यतिरस्कृता किल सुरश्रीजृम्भणैकालयः पृथ्वीपालकिरीटकोटिवलभी पुष्पार्चिताङ्घ्रिर्भवेत् अथ तव धनुः पुण्ड्रेक्षुत्वात् प्रसिद्धमतिद्युति त्रिभुवनवधूमुद्यज्योत्स्नाकलानिधिमण्डलम् सकलजननि स्मारं स्मारन्न तस्मरताम् नरस्त्रिभुवनवधूमोहाम्भोदे प्रपूर्णविदुर्भवेत् प्रसूनशरपञ्चकप्रकटजृम्भणा गुम्फितत्रिलोकमवलोकयत्यमलचेतसा चञ्चलम् अशेषतरुणीजनस्मरविजृम्भणे यः सदा पटुर्भवति ते शिवे त्रिजगदङ्गणाक्षोभणे पाशं प्रपूरितमहासुमतिप्रकाशो यो वा तव त्रिपुरसुन्दरिसुन्दरीणाम् आकर्षणेऽखिलवशीकरणे प्रवीणम् चित्ते दधाति स जगत्त्रयवश्यकृत् स्यात् यस्वान्ते कलयति कोविदस्त्रिलोकी स्तम्भारम्भणचणमत्युदारवीर्यम् मातस्ते विजयनिजाङ्कुशं सयोषा
देवांस्तम्भयति च भूभुजोऽन्यसैन्यम् चापध्यानवशाद्भवोद्भवमहामोहं महाजृम्भणम् प्रख्यातं प्रसवेषु चिन्तनवशात् तत्तच्छरव्यं सुधीः पाशध्यानवशात् समस्तजगतां मृत्योर्वशित्वं महा दुर्गस्तम्भमहाङ्कुशस्य मननान् मायाममेयान्तरेत् न्यासं कृत्वा गणेशग्रहभगणमहायोगिनीराशिपीठैः षड्भिः श्रीमातृकारणैः सहितबहुकलैरष्टवाग्देवताभिः सश्रीकण्ठादियुग्मैर्विमलनिजतनौ केशवाद्यैश्च तत्त्वैः षट्त्रिंशद्भिश्च तत्त्वैर्भगवति भवति यस्मरेत् सत्त्वमेव सुरपतिपुरलक्ष्मीर्जृम्भणातीतलक्ष्मीः प्रभवति निजगेहे यस्य दैवं त्वमार्ये विविधनवकलानां पात्रभूतस्य तस्य त्रिभुवनविदिता सा जृम्भते कीर्तिरच्छा मातस्त्वं भूर्भुवस्वर महर्षि नृपतः सत्यलोकैश्च सूर्ये द्वारज्ञाचार्य शुक्रार्किभिरपि निगमब्रह्मभिः प्रोतशक्तिः प्राणायामादियत्नैः कलयसि सकलं मानसन्ध्यानयोगम् येषां तेषां सपरया भवति सुरकृता ब्रह्म ते जानते च त्वमे बुद्धिर्वाचा परमविदुषो मन्दसरणिः त्वते मातर्ब्रह्म प्रमुखविदुषामाप्तवचसाम् अभून्मे विस्फूर्तिः परतरमहिम्नस्तवनुतिः प्रसिद्धं क्षन्तव्यम् बहुलतरचापल्यमिह मे प्रसीद परदेवते मम हृदि प्रभूतं भयम् विदारय दरिद्रताम् दलय देहि सर्वज्ञताम् निधेः करुणानिधे चरणपदमयुग्मं स्वकम् निवारय जरामृति त्रिपुरसुन्दरि श्रीशिवे इति त्रिपुरसुन्दरी स्तुतिमिमां पठेद्यः सुधीः स सर्वदुरिताटवी पटलचण्डदावानलः भवेन्मनसि वाञ्छितं प्रथितसिद्धिवृद्धिर्भवे दनेकविधसम्पदां पदमनन्यतुल्यो भवेत् पृथिवीपालप्रकटमुकुटस्रग्रजो राजिताङ्घ्रिर्विद्वत्पुञ्जानतिनुति समाराधितो बाधितारिः विद्या सर्वा कलयति हृदा व्याकरोति प्रवाचा लोकाश्चैर्यैर्नवनवपदैरिन्दुबिम्बप्रकाशैः सङ्गीतं गिरिजे कवित्वसरणिं चाम्नाय वाक्यस्मृतिर्व्याख्यानं हृदि तावकीनचरणद्वन्द्वं च सर्वज्ञता श्रद्धां कर्मणि कालिकेति विपुलश्रीजृम्भणं मन्दिरे
सौन्दर्यं वपुषि प्रकाशमतुलं प्राप्नोति विद्वान् कविः भूष्यं वैदुष्यमुद्यद्दिनकरकिरणाकारमाकारतेजः सुव्यक्तं भक्तिमार्गं निगमनिगदिदं दुर्गमं योगमार्गम् आयुष्यं ब्रह्मपोष्यं हरगिरिविशदां कीर्तिमप्येत्य भूमौ देहान्ते ब्रह्मपारं परशिवचरणाकारमप्येति विद्वान् दुर्वाससा महितदिव्यमुनीश्वरेण विद्याकला युवति मन्मथमूर्तिनैतत् स्तोत्रं व्यधायुरुचिरं त्रिपुराम्बिकाया वेदागमैकपटली विदितैकमूर्तेः सदसदनुग्रह निग्रह गृहीत मुनिविग्रहो भगवान् सर्वासामुपनिषदां दुर्वासा जयति देशिकः प्रथमः इति श्रीदुर्वासमहामुनिविरचितं शक्तिमहिम्नस्तोत्रं सम्पूर्णम्।